वज्रशङ्खबाणचापचिह्निताघ्रिपङ्कजं नर्तितायुतारुणाग्रिनिःसरत्प्रभाकुलं वज्रपाणिमुख्यलेखवन्दितं परात्परं सज्जनार्चितं वृषाद्रिसार्वभौममाश्रये। पञ्चबाणमोहनं विरिञ्चि जन्मकारणं काञ्चनाम्बरोज्ज्वलं सचञ्चलाम्बुदप्रभं चञ्चरीकसञ्चयाभचञ्चलालकावृतं किञ्चिदुद्धतभ्रुवं च वञ्चकं हरिं भजे। मङ्गलाधिदैवतं भुजङ्गमागशायिनं सङ्गरारिभङ्गशौण्डमङ्गदाधिकोज्ज्वलम् अङ्गसङ्गिदेहि नाम भङ्गुरार्धदायिनं तुङ्गशेषशैलभव्यशृङ्गसङ्गिनं भजे। कम्बुकण्ठमम्बुजातडम्बराम्बकद्वयं शम्बरारितातमेनमम्बुराशितल्पगं बम्भरार्भकालिभव्यलम्बमानमौलिकं शङ्खकुन्ददन्तवन्तमुत्तमं भजामहे। पङ्कजासनार्चतं शशाङ्कशोभिताननं कङ्कणादिदिव्यभूषणाङ्कितं वरप्रदं कुङ्कुमाङ्कितोरसं सशङ्खचक्रनन्दकं वेङ्कटेशमिन्दिरापदाङ्कितं भजामहे। मुखे चारुहासं करे शङ्खचक्रं गले रत्नमालां स्वयं मेघवर्णं तथा दिव्यशस्त्रं प्रियं पीतवस्त्रं धरन्तं मुरारीं भजे वेङ्कटेशम्। सदा भीतिहस्तं मुदा जानुपाणिं लसन्मेखलं रत्नशोभाप्रकाशं जगत्पादपद्मं महत्पद्मनाभं धरन्तं मुरारीं भजे वेङ्कटेशम्। अहो निर्मलं नित्यमाकाशरूपं जगत्कारणं सर्ववेदान्तवेद्यं विभुं तापसं सच्चिदानन्दरूपं धरन्तं मुरारिं भजे वेङ्कटेशम्। श्रियाविष्टितं वामपक्षप्रकाशं सुरैर्वन्दितं ब्रह्मरुद्रस्तुतं तं शिवं शङ्करं स्वस्ति निर्वाणरूपं धरन्तं मुरारिं भजे वेङ्कटेशम्। महायोगसाध्यं परिभ्राजमानं चिरं विश्वरूपं सुरेशं महेशम्। अहो शान्तरूपं सदा ध्यानगम्यं धरन्तं मुरारीं भजे वेङ्कटेशम्। अहो मत्स्यरूपं तथा कूर्मरूपं महाक्रोडरूपं तथा नारसिंहं भजे कुब्जरूपं विभुजामदज्ञं धरन्तं मुरारीं भजे वेङ्कटेशम्। अहो बुद्धरूपं तथा कल्किरूपं प्रभुं शाश्वतं लोकरक्षामहन्तं पृथक्काललब्धात्मलीलावतारं धरन्तं मुरारिं भजे वेङ्कटेशं। धरन्तं मुरारिं भजे वेङ्कटेशम्। श्रीवेङ्कटाद्रिनिलयः कमलाय कामुः पुमान् अभङ्गविभूतिर्नस्तरङ्गयतु मङ्गलम्। श्रीमदखिलमहीमण्डलमण्डन धरणिधर मण्डलाकण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलसिंहाचलवृषभाचल नारायणाचलाञ्जनाचलादि शिखरिमालाकुलस्य नाथमुखबोधनिधिवीधिगुणसाभरण सत्त्वनिधि भक्तिगुणपूर्ण श्रीशैलपूर्णगुणवसम्पद परमपुरुषा कृपापूरा विभ्रमदन्तुगशृङ्ग गलद्गणगणगङ्गा समालिङ्गितस्य सीमातिगुणरामानुजमुनिनामाङ्किता बाहुभूमाश्रय सुरधामालय वनरामायत वनसीमा परिवृत विसङ्कटतट निरन्तर विजृम्भिता भक्तिरसनिर्घरानन्तार्याहार्य प्रसवणा तारापूरा विभ्रमदसलिलभरभरित महातटाकमण्डितस्य कलिकर्दममलमर्दन कलितोद्यम विलसज्जम नियमादिमा मुनिगण निषेव्यमाण प्रत्यक्षी भवन्निजसलिल समज्जन समज्जन निखिल पापनाशना तीर्थाद्यासितस्य मुरारिसेवकजरादिपीडित निरार्तिजीवन निराशभूसर वरातिसुन्दर सुराङ्गना रतिकराङ्गसौष्ठवकुमारताकृति कुमारतारक समापनोदय धनूनपातक महापदामया विहापनोदित सकल भुवन विदित कुमार दाराभिदानवतीर्थाधिष्ठिस्य धरणितलगत सकल हतकलिल शुभसलिलगत बहुल विविधमल अतिचतुर रुचिरतर विलोकन मात्रा विदलित विविध महापातक स्वामी पुष्करिणी समेतस्य बहुसंकट नरकावट पददुत्कट कलिकंकट कलुषोद्भट जनपातक विनिपातक रुचिनाटक करहाटक कलशाहृता कमलारत शुभमञ्जन जलसज्जन भरित निज दुरित हति निरत जन सतत निरर्गळपेपीयमान सलिल संभृत विशङ्कटकटाह तीर्थ विभूषितस्य एवमादिम भूरि मञ्जिम सर्वपातक गर्भहापक सिधुण्डम्बरहारी शम्बर विविध विपुल पुण्यतीर्थ निवह निवासस्य श्रीमतो वेङ्कटाचलस्य शिखरशेखर महाकल्पशाखी कर्वी भवतति गर्वीकृत गुरुमेर्वीशगिरि मुखोर्वी धरकुलदर्वीकर दयितोर्वीधर शिखरोर्वी सतत सदुर्वीकृति चरणघन घनवगर्भचर्वण निपुणतनुकिरण मसृणित। गिरिशिखर शेखर तरुणिकर तिमिर वाणीपति शर्वाणी दयितेन्द्राणीश्वरा मुखनाणी यो रसवेणी निवसुभवाणी नुतमहिमाणि यस्तरकोणि भवदखिल भुवन भवनोदरा वैमानिक गुरु भूमादिक गुण रामानुजकृत धामाकर कर धामारी दरललामाच्छ कनक दामायित निज रामालय नवकिसलय मयतोरणमालयित वनमालाधरा कालाम्बुदमाला निभनीलालकजालावृत बालाभ्यसलीलामला फालाङ्कसमूलामृत धाराद्वयावधीरणधीर ललिततर विशिदतर घनघरसार मयूर्ध्वशपुण्ड्ररेखाद्वयरुचिरः सुविकस्वर दलभास्वर कमलोदर गतमेदुर नवकेसर ततिभासुर परिपिञ्जर कनकाम्बर कलितादर ललितोदर तदालम्ब जम्बरिपुमणिस्तम्भ गम्भीरी मदम्भस्तम्भ समुज्जृम्भ माणपीवरोरुयुगळ तदालम्ब पृदुल कदली मुकुल मदहरण जङ्घाल जङ्घायुगळ सव्यदळ भव्यकलपीतमल सोनिमल सन्मृदुल सत्किसलय सृजलकारी जलसोणतल पदकमल निजाश्रयबल बन्दीकृता शरदिन्दुमण्डली बिभ्रमदादभ्र शुभ्रपुनर्भ वादिष्ठिताङ्गुली गाढनिपीडित पद्मासना जानुतलावधिलम्ब विडम्बत वारण सुण्डादण्ड विजृम्भित नीलमणिमया कल्पकशाखा विभ्रमदायी मृणाललतायुत समुज्ज्वलतर कनकवलय वेल्लित्तैकतर बाहुदण्डयुगळ युगपदुतित कोटिखरकरतर हिमकरमण्डल जाज्वल्यमान सुदर्शना पाञ्चजन्य समुत्तुङ्गित शृङ्गापरा बाहुयुगळ अभिनवशाण समुत्तेजिता महामहा नीलकण्ठ मदखण्डन निपुण नवीन परितप्तकार्तस्वरा कवचित महानीय पृथुल सालग्राम परम्पराङ्गुम्फित नाभिमण्डल पर्यन्तलम्बमाना प्रालम्बदीप्ति समालम्बित विशालवक्षस्थल गङ्गाझरतुङ्गाकृति भृङ्गावळि भङ्गावह सौदावळि बाधावह धारानिबहरावळि दूराहद्गेहन्तर मोहवह महिमामसृणित महातिमिर पिङ्गाकृति भृङ्गारुनिभाङ्गार दळङ्गामल निष्कासित दुष्कार्यघ निष्कावळि दीपप्रभा नीपत्सवितापप्रद कनकमालिका पिशङ्गित सर्वाङ्ग नवदलित दळवलित मृदुललित कमलतति मदविहति चतुरतर पृथुलतर सरसतर कनकरसमय रुचिरकण्ठिका कमनीय कण्ठ। वाताशनाधिपतिशयन कमलपरिचारण रतिसमेताखिल फणधर ततिमतिकर कनकमय नागाभरण परिवीताखिलाङ्गा वगमितशयन भूताहिराजा जातातिशय रविकोटि परिपाटि धरकोटि रवताटि कितवाटि रसधाटि धरमणिगण किरण विसरण सतत विधुत तिमिर मोह गर्भगेह अपरिमित विविध भुवना भरिताखण्ड ब्रह्माण्ड मण्डल पिचण्डीलः आर्यधुर्यानान्तार्य पवित्रखनित्रपात पात्रीकृत निजचुबक गतव्रणकिण निभूषणवहन सूचिता श्रितजनवत्सलातिशय मड्डुडिण्डिमढमरु जर्घरकाहाळि वटहावली मृदुमर्दलादि मृदङ्गदुन्दुभि डक्काकिमुख हृज्यवाद्यक मधुरमङ्गलनादमेदुर विश्रुमरसरसगान रसरुचिर सन्तत सन्तव्यमान नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादि विविधोत्सवाकृतानन्द श्रीमदानन्दनिलय विमानवास सतत पद्मालय पदपद्मरेणुसञ्चित वक्षस्थलवटवास श्री श्रीनिवास सुप्रसन्नो विजयताम् नाटारविभूपाळा बिलहरि मायामाळवगौळ असावेरी सावेरी शुद्ध सावेरी देवगान्धारी धन्यासी बेगड हिंदुस्तानी कापी तोडी नाटकुरंजी श्रीराग सहना अठाना सारंगी दर्बारूपं तु वराळी वराळी कल्याणी भूरि कल्याणी यमुना कल्याणी हुसेनी जंजूठी कौमारी कानड करहर प्रिया कलहंसा नादनामक्रिया मुखारी तोडी पुन्नागवराळी काम्भोजी भैरवी यदुकुल काम्भोजी आनंद भैरवी शंकराभरण मोहन रेगुप्ति सौराष्ट्री नीलांबरी गुणक्रिया मेघगर्जनी हंसध्वनि शोकवराळी मध्यमावती जंजूटी सुरटी द्विजावंती मलयांबरी कापी परसुधनासरी देशिकतोडी आहिरी वसंत गौळी पंतु केदार गौळ कनकांगी रत्नांगी गानमूर्ते वनस्पती वाचस्पती दानवती मानरूपी सेनापते हनुमत्तोडी धेनुका नाटकप्रिया कोकिलप्रिया रूपवती गायकप्रिया वकुलाभरण चक्रवाक सूर्यकांत हाटकांबरी झंकारध्वनि नटभैरवी कीर्वाणी हरिकाम्बोजी धीरशंकराभरण नागनंदिनी यागप्रिया विश्रुमर सरसगानर सेतत्यादि संतत संतस्यमान नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादि विविधोत्सव कृतानंद श्रीमदानंद निलयवासा संतत पद्मालय। पदपद्मरेणुसञ्चिता वक्षस्थलपटवास श्री श्रीनिवास सुप्रसन्नो विजयतां श्री अल्मेल्मङ्गा समेत श्री श्रीनिवास स्वामी सुप्रीता सुप्रसन्नो वरदो भूत्वा पवसपाटली पालश बिल्वपुन्नाग चूत कदली चंदन चंपक मंजुल मंदार हिंजुलादि तिलकमातुलुंग नारिकेळ क्रौंच शोक माधुक मलक हिंदुक नागकेतक पूर्णकुंद पूर्णगंध रसकंद वनवंजुल खर्जूरसाल कोविदार हिंतालपनस विकट वैकसवरुण तरुगमरण विचुलंकाश्वत्थ यक्षवसुध वर्माधमन्त्रिणी तिन्त्रिणी बोधिन्य क्रोध घट पटल जम्बूमतल्ली वीरतुचुल्ली वसति वासति जीवनी पोषणी प्रमुख निखिल संदोहतमाला माला महित विराजमान चषक मयूर हंस भारद्वाज कोकिल चक्रवाक कपोत गरुड नारायण नानाविध पक्षि जाति समूह ब्रह्मक्षत्रिय वैश्य शूद्र नानाजातुद्भव देवता निर्माण माणिक्य वज्र वैडूर्य गोमेधिक पुष्यराग पद्मरागेन्द्र प्रवालमौक्तिक स्फटिक हेम रत्नखचित दगद्धगायमान रथगजतुरगपदादिसेव समूह भेरी मद्दळ मुरवक झेल्लरी शङ्खकहाळ नृत्यगीत तालवाद्य कुम्भवाद्य पञ्चमुखवाद्य अहमी मार्गन्नटीवाद्य किटिकुन्तलवाद्य सुरटी चौण्डोवाद्य तिमिलकवितावाद्य तक्कराग्रवाद्य घण्टिताडन ब्रह्मताळ समताळ कोट्टारीताळ ढक्करीताळ यक्काळधारावाद्य पटहकांशवाद्य भरतनाट्य लङ्कार किन्नर किंपुरुष रुद्रवीणा मुखवीणा वायुवीणा तुम्बुरवीणा गन्धर्ववीणा नारदवीणा स्वरमण्डल रावणहस्त वीणास्तक्रियालां क्रियालां कृतानेकविधवाद्य वापी कूपतटाकादि गङ्गा यमुना रेवा वरुणा सोणनदी शोभनदी सुवर्णमुखी वेगवती नेत्रवती क्षीरनदी बाहुनदी गरुडनदी कावेरी ताम्रपर्णी प्रमुखा महापुण्यनदी नदज सजलतीर्थैः सहोभया कूलङ्गत सदा प्रवाह ऋग्यजुस्सामधर्वणवेदशास्त्रेतिहास पुराण सकलविद्याघोष भानुकोटिसुप्रकाश चन्द्रकोटिसमाननित्यकल्याण परम्परोत्तरोत्तराभिवृद्धिर्भूयादिति भवन्तो महान्तोऽनुगृह्णातु ब्राह्मण्यो राजा धार्मिकोऽस्तु। देशोऽयं निरुपद्रवोऽस्तु। सर्वे साधुजनाः सुखिनो विलसन्तु। समस्तसन्मङ्गलानि सन्तु। उत्तरोत्तराभिवृद्धिरस्तु। सकलकल्याणसमृद्धिरस्तु। हरिः ओम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणधोक्षजः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः। रमानादो महीभर्ता भूधरः पुरुषोत्तमः। चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावासः श्रीनिवासः श्रियपतिः। अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। इतीदं कीर्तितं यस्य विष्णोरमिततेजसः। त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात्। यद्यदिष्टतमं लोके तत्तत्प्राप्नोत्यसंशयः। ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदम्। विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं। सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं। मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं। स्वामी पुष्करिणी तीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमो देवो न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम्। श्रीवेङ्कटेशं लक्ष्मीशमनिष्टघ्नमभीष्टदम्। चतुर्मुखाख्यतनयं श्रीनिवासं भजे नीशम्। यदपाङ्गलवेनैव ब्रह्माद्या स्वपदं ययुः महाराजाधिराजं तं श्रीनिवासं भजे नीशम्। अनन्तवेदसन्वेद्यं निर्दोषं गुणसागरम् अतीन्द्रियं नित्यमुक्तं श्रीनिवासं भजे नीशम्। स्मरणात् सर्वपापघ्नं स्तवनादिष्टवर्णिनं दर्शनात् मुक्तिदं चेशं श्रीनिवासं भजे निशम्। आशेषशयनं शेषशयनं शेषसायिनं शेषाद्रिसमशेषं च श्रीनिवासं भजे निशम्। भक्तानुग्राहकं विष्णुं सुशान्तं गरुडध्वजं प्रसन्नवक्त्रनयनं श्रीनिवासं भजे निशम्। भक्तिभक्तिसुपासेन भक्तसत्पादपङ्कजं सनकादिध्यानगम्यं श्रीनिवासं भजे निशम्। गङ्गादितीर्थजनकपादपद्मं सुतारकं शङ्खचक्राभयवरं श्रीनिवासं भजे निशम्। सुवर्णमुखितीरस्थं सुवर्णेड्यं सुवर्णदं सुवर्णाम्बं सुवर्णाङ्गं श्रीनिवासं भजे निशम्। श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीभ्यं श्रीनिवासं भजे निशम्। वैकुण्ठवासं वैकुण्ठत्यागं वैकुण्ठसोदरं वैकुण्ठदं विकुण्ठराजं श्रीनिवासं भजे निशम्। वैकुण्ठदं विकुटाजं श्रीनिवासं भजे निशम्। वेदोद्धारमत्स्यरूपं स्वच्छाकारं यदृच्छया सत्यव्रतोद्धारं सत्यं श्रीनिवासं भजे निशम्। महागाध जलाधारं कच्छपं मन्दरोधरं सुन्दराङ्गं च गोविन्दं श्रीनिवासं भजे निशम्। वरं श्वेतवराहाख्यं संहारं धरणीधरं स्वदंष्ट्राभ्यां धरद्वारं श्रीनिवासं भजे निशम्। प्रह्लादाह्लादकं लक्ष्मीनृसिंहं भक्तवत्सलं दैत्यमत्ते भदमनं श्रीनिवासं भजे निशम्। नमस्ते वासुदेवाय नमः सङ्कर्षणाय च वामनाय नमस्तुभ्यं श्रीनिवासस्वरूपिणे। वामनं वामनं पूर्णकामं भावनावमानवं वामनं वामनं पूर्णकामं भानवमानवं। मायिनं बलिसम्मोहं श्रीनिवासं भजे निशम्। चन्द्राननं कुन्ददन्तं कुराजघ्नं कुठारिणं सुकुमारीं भृगुऋषेः श्रीनिवासं भजे निशम्। श्रीरामं दशदिग्व्यापं श्रीरामं दशदिग्व्याप्तं दशेन्द्रियनियामकं दशास्यघ्नं दाशरथिं श्रीनिवासं भजे निशम्। गोवर्धनोद्धरं बालं वसुदेवं यदुत्तमं देवकीतनयं कृष्णं श्रीनिवासं भजे निशम्। नन्दनन्दनमानन्दम् इन्द्रनीलं निरञ्जनं श्रीयशोदायशोदं च श्रीनिवासं भजे निशम्। गोबृन्दावनगं बृन्दावनगं गोकुलाधिपं पुरुगायं जगन्मोहं श्रीनिवासं भजे निशम्। पारिजातहरं पापहरं गोपीमनोहरं गोपीवस्त्रहरं गोपं श्रीनिवासं भजे निशम्। कंसान्तकं शंसनीयं शशान्तं संश्रुतिच्छिदं संशेयच्छेदि संवेद्यं श्रीनिवासं भजे निशम्। कृष्णापतिं कृष्णगुरुं कृष्णामित्रमभीष्टदं कृष्णात्मकं कृष्णसखं श्रीनिवासं भजे निशम्। कृष्णाभिमर्दनं गोपैः कृष्णोपवनलोलुपं कृष्णातातं महोत्कृष्टं श्रीनिवासं भजे निशम्। बुद्धं सुबोधं दुर्बोधं बोधात्मनं बुधप्रियं विबुधेशं बुधैर्भोज्यं श्रीनिवासं भजे निशम्। कल्किनं तुरगारूढं कलिकल्मषनाशनं कल्याणदं कलिघ्नं च श्रीनिवासं भजे निशम्। श्रीवेङ्कटेशं मत्स्वमिन् ज्ञाननन्ददयानिधे भक्तवत्सलभो विश्वकुटुम्बिन्नधुनवा माम् अनन्तवेदसंवेद्य लक्ष्मीनाथाण्डकारण ज्ञानानन्दैश्वर्यपूर्ण नमस्ते करुणाकर। अनन्तवेदसंवेद्य लक्ष्मीनाथाण्डकारण ज्ञानानन्दैश्वर्यपूर्ण नमस्ते करुणाकर। नमस्ते करुणाकर। नमस्ते करुणाकर। दैवत दैवत मंगल मंगल पावन पावन कारण कारण वेंकटभूधर मौलि विभूषण माधव भूधव देव जयी भव। वारिद सन्निभ देह दयाकर शारद नीरज चारु विलोचन देव शिरोमणि पाद सरोरुह। गुह वेङ्कटशैलपते विजयी भव। अञ्जनशैलनिवास निरञ्जन रञ्जित सर्वजनाञ्जनमेचक मामभिषिञ्च कृपामृतशीतल श्रीकरवर्षिदृशा जगदीश्वर। वीतसमाधिकसारगुणाकर केवलसत्त्वतनो पुरुषोत्तम भीम भवान्नवतारण कोविद वेङ्कटशैलपते विजयी भव। स्वामी सरोवरतीररमाकृत केलिमहारसलालसमानस सारतपोधन चित्तनिकेतन वेङ्कटशैलपते विजयी भव। आयुधभूषणकोटिनिवेशित शङ्करधाङ्गजितामत संमत श्वेतरदुर्घटसङ्घटनक्षम वेङ्कटशैलपते विजयी भव। पङ्कजनानिलयाकृतिसौरभ वासितशैलवनोपवनान्तर मन्द्रमहास्वनिमङ्गलनिर्झर वेङ्कटशैलपते विजयी भव। नन्दकुमारक गोकुलपालक गोपवधूवर कृष्णपरात्पर श्रीवसुदेव जन्मभयापह वेङ्कटशैलपते विजयी भव। शैशवपातितपातकिपूतन धेनुककेशिमुखासुरसूदन कालियमर्दन कंसनिरासक मोहतमोपह कृष्णजयी भव। पालितसङ्गर भागवत प्रिय सारथिताहित तोषपृधासुत पाण्डवदूत पराकृत भूभर पाहि परावरनाथ परायण। शातमुखासु विभञ्जन पाटव सत्रिशिरकरदूषणदूषण श्रीरघुनायक राम रमासख विश्वजननी हरे विजयी भव। राक्षससोदर भीतिनिवारक शारद सीतमयूखमुखाम्बुज रावण दारुण वारण दारण केसरि पुङ्गव देव जयी भव। कानन वानर वीरवनेचर कुञ्जर सिंह मृगादिषु वत्सल श्रीवरसूरि निरस्तभवादर वेङ्कटशैलपते विजयी भव। वादिसाध्वसकृत्सिरिकथितं स्तवनं महत् वृषशैलपतेः श्रेयस्कामो नित्यं पठेत् सुधीः। श्रीवेङ्कटाचल विभो परावतारा गोविन्दराज गुरुगोपकुलावतारा श्रीपुराधीश्वर जयादिमदेव देवा नाथ प्रसीद नतकल्पतरो नमस्ते। लीला विभूति जनता परिरक्षणार्थं दिव्य प्रबोध सुखयोगी समप्रभावा स्वामिन् भवत्पद सरोरुह सात्कृतं तं। योगीश्वरं शठरिपुं कृपया प्रदेहि। श्रीभूमिनायक दयाकर दिव्यमूर्ते देवादिदेव जगदेक शरण्य विष्णु गोपांगना कुच सरोरुह भृंगराजा गोविंद राज विजयी भव कोमलांगा। देवादिदेव फणिराज विहंगराजा राजकिरीटमणिराजि विराजितांघ्रे राजाधिराज यदुराज कुलाधिराजा गोविंद राज विजयी भव गोपचंद्र। कासारयोगि परमाद्भुत भक्तिबद्धा वाङ्मल्यभूषित महोत्पल रम्यपाद गोपाधिनाद वसुदेव कुमार कृष्ण गोविंद राज विजयी भव गोकुलेन्द्र। श्रीभूतयोगि परिकल्पित दिव्यमाना ज्ञान प्रदीप परिदृष्ट गुणामृताब्दे गोगोपजाल परिरक्षण बद्ध दीक्षा गोविंद राज विजयी भव गोपवन्द्या। मान्यानुभाव महदाह्वय योगि दृष्टा श्रीशंख चक्र कमला सहितामलांगा गोपी जनप्रिय चरित्र विचित्र वेषा गोविंद राज विजयी भव गोपनाथ। श्रीमद्मिदीय पद पंकज भक्तनिष्ठा श्रीभक्तिसार मुनि निश्चित मुख्य तत्त्वा गोपी जनातिहर गोपजनान्तरंगा गोविंद राज विजयी भव गोपरत्ना। श्रीमत्परांकुश मुनीन्द्र सहस्रगाथा संस्तूयमान चरणाम्बुज सर्वशेषिन् गोपाल वंश तिलकाच्युत पद्मनाभा गोविंद राज विजयी भव गोपवेशा। शेषाचले महति पादप पक्षि जन्मा त्वद्भक्तितः स्पृहयता कुलशेखरेण राज्ञा पुनः पुनरुपासित पादपद्मा गोविंद राज विजयी भव गोरसज्ञा। श्री विष्णु चित्त कृत मंगल दिव्य सूक्ते तन्मानुसाम्बुरुह कल्पित नित्यवासा गोपाल बाल युवती विट सार्वभौमा गोविंद राज विजयी भव गोवृषेन्द्र। श्री विष्णु चित्त कुलनंदन कल्पवल्ली गोपालकांत विनिवेशित माल्यलोला गोपांगना कुच कुलाचल मध्य सुप्ता गोविंद राज विजयी भव गोधनाढ्या। भक्तांग्रिरेणु मुनिना परमं तदीया शेषत्वमाश्रितवता विमलेन नित्यं प्रबोधिकस्तुतिकृता ह्यवबोधिता श्रीगोविन्द राज विजयी भव गोपबन्धु। श्रीपाणिनामक महामुनिगीयमाना। दिव्यानुभावदयामनदृङ्गचलाढ्या सर्वार्थ रक्षण विचक्षण चक्रपाणि सर्वात्मरक्षण विचक्षण चक्रपाणि गोविन्दराज विजयी भव गोपिकेन्द्र। भक्तोत्तमाय परकाल मुनीन्द्र नाम्ने विश्राणितातुल महाधनमूलमन्त्र पूर्णानुकम्प पुरुषोत्तम पुष्कराक्षा गोविन्दराज विजयी भव गोसनाथ। सत्त्वोत्तरे चरमपर्वणि सक्तचित्ते शान्ते सदा मधुरपूर्वकवाङ्मुनीन्द्रे नाथ प्रसन्न हृदयाम्बुजनन्दसूनो गोविन्दराज विजयी भव कुन्ददन्त। भक्त प्रपन्न कुलनायक भाष्यकारा संकल्प कल्पतरु दिव्य फलामरात्मन् श्रीशेषशैल कथकाश्रित शेषसायि गोविन्दराज विजयी भव विश्वमूर्ति। देव प्रसीद करुणाकर भक्तवर्गे सेनापति प्रणिहिताखिल लोकभारा श्रीवास दिव्य नगराधिपराज राजा गोविन्दराज विजयी भव वेदवेद्या। श्रीमच्छचारि करुणाश्रित देवगाना पारज्ञनाथ मुनिसन्नुत पुण्यकीर्ते गोब्राह्मण प्रिय गुरो श्रित पारिजाता गोविन्दराज जगतां कुरु मङ्गलानि गोविन्दराज जगतां कुरु मङ्गलानि। श्रीमानाम्बोधिकन्या विहरणभवनीभूतवक्षप्रदेशः भास्वद्भोगीन्द्रभूमिधरवरशिखर प्रान्तकेलीरसज्ञः शश्वद्ब्रह्मेन्द्रवह्निप्रमुख सुरवराराध्यमानाङ्घ्रिपद्मः पायान्मां वेङ्कटेशः प्रणतजनमनः कामनाकल्पशाखी। यस्मिन् विश्वं समस्तं चरमचरमिदं दृश्यते वृद्धिमेति बृह्यत्यन्ते च तादृग्विभव विलसितः सोऽयमानानन्दमूर्तिः। पद्मावासामुकाम्बोरुह मदमधुविद्विभ्रमोन्निद्रचेताः शश्वद्भूयाद्विनम्राखिलमुनिनिवहो भूयसे श्रेयसे मे। वन्दे देवं महान्तं दरहसितल स्वद्वक्त्रचन्द्राभिरामं नव्यो निद्रावदाताम्बुजरुचिर विशालेक्षणद्वन्द्वरम्यम्। राजान्मार्ताण्डतेजः प्रसितशुभमहाकंस्तुभोद्भास्युरस्कं शान्तं श्रीशङ्खचक्राद्यमलकरयुतं भव्यपीताम्बराढ्यम्। पायाद्विश्वस्य साक्षी प्रभुरखिल जगत्कारणं शाश्वतोऽयं पादप्रह्वाघराशि प्रशमन निभृताम्बोधर प्राभवो माम्। व्यक्ताव्यक्तस्वरूपो दुरधिगमपदः प्राक्तनीनां च वाचां ध्येयो योगीन्द्रचेतः सरसजनियतानन्ददीक्षाविहारः। आद्यं तेजो विशेषैरुपगत दशदिग्मण्डलाभ्यन्तरालं सूक्ष्मं सूक्ष्मातिरिक्तं भवभयहरणं दिव्यभव्यस्वरूपम्। लक्ष्मीकान्तं खगेन्द्रध्वजमघशमनं कामितार्थैकहेतुं वन्दे गोविन्दमिन्दीवर नवजलदश्यामलं चारुहासम्। राकाचन्द्रोपमास्यं ललितकुवलयश्याममम्भोजनेत्रं ध्यायाम्याजानुबाहुं हलिनलिनगदाशारङ्गरेकां चिताङ्घ्रिम्। कारुण्यं चत्कटाक्षं कलशजलधिजापीनवक्षोजकोशा श्लेषावाताङ्गराग्रोच्छय ललितनवाङ्कोरुवक्षस्थलाढ्यम्। श्रीमन्सम्पूर्णसीतद्युतिहसनमुखं रम्यबिम्बाधरोष्ठं ग्रीवाप्रालम्भिवक्षस्थल सततनटैद्वैजयन्ती विलासम्। आदर्शौपम्यगण्ढ प्रतिफललित सत्कुण्डलस्रोतयुग्मं तौमि त्वां ज्योतमनोत्तम मणिरुचिरानल्पकोटीरकान्तौ। सप्रेमौत्सुक्यलक्ष्मी दरहिसितमुखाम्बोरुहामोदलुभ्य मत्तद्वैरेफविक्रीडितनिजहृदयो देवदेवो मुकुन्दः। स्वस्ति श्रीवत्सवक्षाः श्रितजनसुपदः शाश्वतं मे विदध्यात्। न्यस्तप्रत्यग्रकसूर्यनुपम तिलकप्रोल्लसत्पालभागः श्रीमान् शेषाद्रिनाथो मुनिजनहृदयाम्भोजसद्राजहंसः। सेवासक्तामरेन्द्रप्रमुखसुरकिरीटार्चितात्माङ्घ्रिभीटः लोकस्यालोकमात्राद्विहरति रचयन् यो दिवारात्रलीलां सोऽयं मां वेङ्कटेशप्रभुरधिक कृपावारिधिः पातु शश्वत्। श्रीशेषशर्माभिनवोपलुप्ता प्रियेण भक्ता च समर्पितेयम् श्रीवेङ्कटेशप्रभुकण्ठभूषा विराजतां श्रीनवरत्नमाला।